ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీ మహాసరస్వత్యే నమః. శ్రీగురుభ్యో నమః. హరి ఓం. ఓం గణానాం త్వా గణపతిగం హవామహే కవిం కవీనాం ఉపమస్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పతాన శృణ్వన్ నోతిభిः सीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्रयवतु गुरुर्ब्रह्म गुरुर्विष्णुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः. श्री महागणाधिपतये नमः. श्री महासरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरिः ओम्. ओं शान्ता पृथिवी शिवमन्तरिक्षं द्योर्नो देव्यभयन्नो अस्तु शिवा दिशः प्रतिश उद्दिशो न आपो विश्वतः परिपान्तु सर्वतः शान्तिः शान्तिः शान्तिः. ओं नमो ब्रह्मणे नमोऽस्त्वग्नये नमः पृथिव्यै नम ओषधीभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि. ओं शान्तिः शान्तिः शान्तिः. उदित्यं जातवेदसं देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् अपत्येताय वो यथा नक्षत्रायन्त्यक्तुभिः सूराय विश्वचक्षसे अदृश्रमस्य केतवो विरस्मयोजना अनु भ्राजन्तो अग्नयो यथा तरुणिर्विश्वदर्शतो ज्योतिष्कुर्दश सूर्या विश्वमाभासिरोचनं प्रत्यङ्गदेवानां विचः प्रत्यङ्गदेशीमानुषान् प्रत्यङ्गविश्वं स्वदृशे येनापावकचक्षसाभुरण्यं तं जनां अनु त्वं वरुण पश्यसि विद्या मे शिरतुस्पर्ध्वहामिमानो अक्तुभिः पश्यञ्जन्मानि सूर्य सप्तत्वा हरितो रथे वहन्ति देवसूर्य शोचिष्के संविचक्षण अयुक्तसप्तसन्ध्यवः सूरो रथस्य नप्त्यः ताभिर्याति स्वयुक्तिभिः उद्वयन्तमसस्परिज्योतिष्पश्यन्त उत्तरं देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् उद्यन्नद्यमित्रमः आरोहन्नुत्तरां दिवं रुद्रोगं मम सूर्यहरिमाणं च नाशय सुकेषु मे हरिमाणं रोपणाकासु दध्मसि अधो हारिद्रवेषु मे हरिमाणं निदध्मसि उदगादयमादित्यो विश्वेन सहसा सह द्विषन्तं मह्यं रन्धयन्मो अहं द्विषते रथम्. ॐ नमो नारायणाय भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्यः प्रचोदयात्. ॐ शान्तिः शान्तिः शान्तिः.